श्रीगणेशाय नमः। अथ श्री मंगलागौरी स्तोत्र। ओम ह्रीं श्रीं क्लीं सर्वपूज्ये देवी मंगलचंडिके ऐं क्रूं फट् स्वाहेत्येवं चाप्येकविंशाक्षरो मनुः पूज्यः कल्पतरुश्चैव भक्तानां सर्वकामदः दशलक्षजपेनैव मन्त्रसिद्धिर्भवेन्द्रिणां मन्त्रसिद्धिर्भवेद् यस्य स विष्णुः सर्वकामदः ध्यानं च श्रूयतां ब्रह्मन् वेदोक्तं सर्वसम्मतं देवीं षोडशवर्षीयां रम्यां सुस्थिरयौवनां सर्वरूपगुणाढ्यां च कोमलाङ्गीं मनोहरां श्वेतचम्पकवर्णाभां चन्द्रकोटिसमप्रभां वह्निशुद्धांशुकाधानां रत्नभूषणभूषितां बिभ्रतीं कबरीभारं मल्लिकामाल्यभूषितां बिम्बोष्टीं सुदतीं शुद्धां शरत्पद्मनिभाननां ईषद्धास्य प्रसन्नास्यां सुनीलोत्पललोचनां जगद्धात्रीं च दात्रीं च सर्वेभ्यः सर्वसम्पदां संसारसागरे घोरे पीतरूपां वरां भजे देव्याश्च ध्यानमित्येवं स्तवनं श्रूयतां मुने प्रयतः सङ्कटग्रस्तो येन तुष्टाव शङ्करः रक्ष रक्ष जगन्मातर देवी मंगलचंडिके संहर्त्री विपदां राशिर् हर्षमंगलकारिके हर्षमंगलदक्षे च हर्षमंगलचंडिके शुभे मंगलदक्षे च शुभमंगलचंडिके मंगले मंगलार्हे च सर्वमंगलमंगले शतां मंगलदे देवी सर्वेषां मंगलालये पूज्या मंगलवारे च मंगलाभीष्टदैवते पूज्ये मंगलभूपस्य मनुवंशस्य सन्ततं मंगलाधिष्ठात्रिदेवी मंगलानां च मंगले संसारमंगलाधारे मोक्षमंगलदायिनि सारे च मंगलाधारे पारे त्वं सर्वकर्मणां प्रतिमंगलवारे च पूज्ये त्वं मंगलप्रदे स्तोत्रेणानेन शम्भुश्च स्तुत्वा मंगलचण्डिकां प्रतिमंगलवारे च पूजां कृत्वा गतः शिवः देव्याश्च मंगलस्तोत्रं यः शृणोति समाहितः तन्मङ्गलं भवेच्छस्वन् न भवेत् तद् अमङ्गलं प्रथमे पूजिता देवी शम्भुना सर्वमङ्गला द्वितीये पूजिता देवी मंगलेन ग्रहेण च तृतीये पूजिता भद्रा मंगलेन नृपेण च चतुर्थे मंगले वारे सुन्दरीभिश्च पूजिता पंचमे मंगलाकाङ्क्षैर्नरैर्मङ्गलचण्डिका पूजिता प्रतिविश्वेषु विश्वेशैः पूजिता सदा ततः सर्वत्र सम्पूज्य सा बभूव सुरेश्वरी देवादिभिश्च मुनिभिर्मनुभिर्मानवैर्मुने देव्याश्च मंगलस्तोत्रं यः शृणोति समाहितः तन्मङ्गलं भवेच्छस्वन् न भवेत् तद् अमङ्गलं वर्धन्ते तत्पुत्रपौत्रा मंगलं च दिने दिने। अथ श्री मंगल स्तोत्र। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं
ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्ताप नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। अथ श्री मंगल कवच रक्तांबरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः अंगारकः शिरो रक्षेन्मुखं वै धरणीसुतः स्रवौ रक्तांबरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः कटिं मे ग्रहराजश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। अथ श्री हनुमान मंगलाष्टकम्। वैशाखे मासि कृष्णायां दशम्यां मन्दवासरे पूर्वाभाद्रा प्रभूताय मङ्गलं श्रीहनुमते करुणारसपूर्णाय फलापूपप्रियाय च माणिक्यहारकण्ठाय मङ्गलं श्रीहनुमते सुवर्चलाकलत्राय चतुर्भुजधराय च उष्ट्रारूढाय वीराय मङ्गलं श्रीहनुमते दिव्यमङ्गलदेहाय पीताम्बरधराय च तप्तकाञ्चनवर्णाय मङ्गलं श्रीहनुमते भक्तरक्षणशीलाय जानकीशोकहारिणे सृष्टिकारणभूताय मङ्गलं श्रीहनुमते रम्भावनविहाराय गन्धमादनवासिने सर्वलोकैकनाथाय मङ्गलं श्रीहनुमते पञ्चाननाय भीमाय कालनेमिहराय च कौण्डिन्यगोत्रजाताय मङ्गलं श्रीहनुमते केसरीपुत्रदिव्याय सीतान्वेषपराय च वानराणां वरिष्ठाय मङ्गलं श्रीहनुमते। अथ श्री शिवमङ्गलस्तोत्रम्। मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्निलोचनो मम मङ्गलं यन्मङ्गलं कुमारस्य गिरिजाकल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलं मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलं गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलं त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलं ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलं हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलं यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम्। अथ श्री सिद्धकुञ्जिका स्तोत्रम्। शिव उवाच शृणु देवि प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमं येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत् न कवचं नार्गलास्तोत्रं
कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनं कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत् अतिगुह्यतरं देवि देवानामपि दुर्लभं गोपनीयं प्रयत्नेन स्वयोनिरिव पार्वती मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठमात्रेण संसिद्धित् कुञ्जिकास्तोत्रमुत्तमम् अथ मन्त्रः ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ॐ ग्लौं हूं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डायै विच्चे ज्वल हं सं लं क्षं फट् स्वाहा नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिनि नमः कैटभहारिण्यै नमस्ते महिषार्दिनि नमस्ते शुम्भहन्त्यै च निशुम्भासुरघातिनि जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे ऐङ्कारी सृष्टिरूपायै ह्रीङ्कारी प्रतिपालिका क्लीङ्कारी कामरूपिण्यै बीजरूपे नमोऽस्तु ते चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चे चाभयदा नित्यं नमस्ते मन्त्ररूपिणि धाम धीम धूम धूर्जटिः पत्नी वां वीं ऊं वागधीश्वरी क्रां क्रीं क्रूं कुञ्जिका देवी शां शीं शूं मे शुभं कुरु हुं हुं हुङ्काररूपिण्यै जं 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 जम्भनादिनि ह्रां ह्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमो नमः अं कं चं टं तं पं यं शं वीं दूं ऐं वीं हं क्षं धिजाग्रं धिजाग्रं त्रोटय त्रोटय दीप्तं कुरु कुरु स्वाहा पां पीं पूं पार्वती पूर्णा खां खीं खूं खेचरी तथा शां शीं शूं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिः अरण्ये रोदनं यथा श्रीमङ्गला गौरी श्रीमङ्गलदेव श्रीहनुमद्देव श्रीशाम्ब सदाशिव श्रीजगदम्बार्पणमस्तु। अथ श्रीमङ्गला गौरी स्तोत्र। ॐ ह्रीं श्रीं क्लीं सर्वपूज्ये देवी मङ्गलचण्डिके ऐं क्रूं फट् स्वाहेत्येवं चाप्येकविंशाक्षरो मनुः पूज्यः कल्पतरुश्चैव भक्तानां सर्वकामदः दशलक्षजपेनैव मन्त्रसिद्धिर्भवेन्द्रिणां मन्त्रसिद्धिर्भवेद् यस्य स विष्णुः सर्वकामदः ध्यानं च श्रूयतां ब्रह्मन् वेदोक्तं सर्वसम्मतं देवीं षोडशवर्षीयां रम्यां सुस्थिरयौवनां सर्वरूपगुणाढ्यां च कोमलाङ्गीं मनोहरां श्वेतचम्पकवर्णाभां चन्द्रकोटिसमप्रभां वह्निशुद्धांशुकाधानां रत्नभूषणभूषितां बिभ्रतीं कबरीभारं मल्लिकामाल्यभूषितां बिम्बोष्टीं सुदतीं शुद्धां शरत्पद्मनिभाननां ईषद्धास्य प्रसन्नास्यां सुनीलोत्पललोचनां जगद्धात्रीं च दात्रीं च सर्वेभ्यः सर्वसम्पदां संसारसागरे घोरे पीतरूपां वरां भजे देव्याश्च ध्यानमित्येवं स्तवनं श्रूयतां मुने प्रयतः सङ्कटग्रस्तो येन तुष्टाव शङ्करः रक्ष रक्ष जगन्मातर देवी मङ्गलचण्डिके संहर्त्री विपदां राशिर् हर्षमङ्गलकारिके हर्षमङ्गलदक्षे च हर्षमङ्गलचण्डिके शुभे मङ्गलदक्षे च शुभमङ्गलचण्डिके मङ्गले मङ्गलार्हे च सर्वमङ्गलमङ्गले शतां मङ्गलदे देवी सर्वेषां मङ्गलालये पूज्या मङ्गलवारे च मङ्गलाभीष्टदैवते पूज्ये मङ्गलभूपस्य मनुवंशस्य सन्ततं मङ्गलाधिष्ठात्रिदेवी मङ्गलानां च मङ्गले संसारमङ्गलाधारे मोक्षमङ्गलदायिनि सारे च मङ्गलाधारे
पारे त्वं सर्वकर्मणां प्रतिमङ्गलवारे च पूज्ये त्वं मङ्गलप्रदे स्तोत्रेणानेन शम्भुश्च स्तुत्वा मङ्गलचण्डिकां प्रतिमङ्गलवारे च पूजां कृत्वा गतः शिवः देव्याश्च मङ्गलस्तोत्रं यः शृणोति समाहितः तन्मङ्गलं भवेच्छस्वन् न भवेत् तद् अमङ्गलं प्रथमे पूजिता देवी शम्भुना सर्वमङ्गला द्वितीये पूजिता देवी मङ्गलेन ग्रहेण च तृतीये पूजिता भद्रा मङ्गलेन नृपेण च चतुर्थे मङ्गले वारे सुन्दरीभिश्च पूजिता पञ्चमे मङ्गलाकाङ्क्षैर्नरैर्मङ्गलचण्डिका पूजिता प्रतिविश्वेषु विश्वेशैः पूजिता सदा ततः सर्वत्र सम्पूज्य सा बभूव सुरेश्वरी देवादिभिश्च मुनिभिर्मनुभिर्मानवैर्मुने देव्याश्च मङ्गलस्तोत्रं यः शृणोति समाहितः तन्मङ्गलं भवेच्छस्वन् न भवेत् तद् अमङ्गलं वर्धन्ते तत्पुत्रपौत्रा मङ्गलं च दिने दिने। अथ श्री मङ्गलस्तोत्र। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभागो भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। अथ श्री मङ्गलकवच। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः अङ्गारकः शिरो रक्षेन्मुखं वै धरणीसुतः स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः कटिं मे ग्रहराजश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। अथ श्री हनुमान मङ्गलाष्टकम्। वैशाखे मासि कृष्णायां दशम्यां मन्दवासरे पूर्वाभाद्रा प्रभूताय मङ्गलं श्रीहनुमते करुणारसपूर्णाय फलापूपप्रियाय च माणिक्यहारकण्ठाय मङ्गलं श्रीहनुमते सुवर्चलाकलत्राय
चतुर्भुजधराय च उष्ट्रारूढाय वीराय मङ्गलं श्रीहनुमते दिव्यमङ्गलदेहाय पीताम्बरधराय च तप्तकाञ्चनवर्णाय मङ्गलं श्रीहनुमते भक्तरक्षणशीलाय जानकीशोकहारिणे सृष्टिकारणभूताय मङ्गलं श्रीहनुमते रम्भावनविहाराय गन्धमादनवासिने सर्वलोकैकनाथाय मङ्गलं श्रीहनुमते पञ्चाननाय भीमाय कालनेमिहराय च कौण्डिन्यगोत्रजाताय मङ्गलं श्रीहनुमते केसरीपुत्रदिव्याय शीतान्वेषपराय च वानराणां वरिष्ठाय मङ्गलं श्रीहनुमते। अथ श्री शिवमङ्गलस्तोत्रम्। मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्निलोचनो मम मङ्गलं यन्मङ्गलं कुमारस्य गिरिजाकल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलं। मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलं गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलं। त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलं। ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलं। हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलं। यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम्। अथ श्री सिद्धकुञ्जिका स्तोत्रम्। शिव उवाच शृणु देवि प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमं येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। न कवचं नार्गलास्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनं कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवि देवानामपि दुर्लभं गोपनीयं प्रयत्नेन स्वयोनिरिव पार्वती मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठमात्रेण संसिद्धित् कुञ्जिकास्तोत्रमुत्तमम्। अथ मन्त्रः ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ॐ ग्लौं हूं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डायै विच्चे ज्वल हंसं लं क्षं फट् स्वाहा। नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिनि नमः कैटभहारिण्यै नमस्ते महिषार्दिनि नमस्ते शुम्भहन्त्यै च निशुम्भासुरघातिनि। जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे ऐङ्कारी सृष्टिरूपायै ह्रीङ्कारी प्रतिपालिका क्लीङ्कारी कामरूपिण्यै बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चे चाभयदा नित्यं नमस्ते मन्त्ररूपिणि। धां धीं धूं धूर्जटिः पत्नी वां वीं ऊं वागधीश्वरी क्रां क्रीं क्रूं कुञ्जिका देवी शां शीं शूं मे शुभं कुरु। हुं हुं हुङ्काररूपिण्यै जं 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 जम्भनादिनि ह्रां ह्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमो नमः। अं कं चं टं तं पं यं शं वीं दूं ऐं वीं हं क्षं धिजाग्रं धिजाग्रं त्रोटय त्रोटय दीप्तं कुरु कुरु स्वाहा। पां पीं पूं पार्वती पूर्णा खां खीं खूं खेचरी तथा शां शीं शूं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिः अरण्ये रोदनं यथा।
श्रीमङ्गला गौरी श्रीमङ्गलदेव श्रीहनुमद्देव श्रीसाम्ब सदाशिव श्रीजगदम्बार्पणमस्तु। अथ श्रीमङ्गला गौरी स्तोत्र। ॐ ह्रीं श्रीं क्लीं सर्वपूज्ये देवी मङ्गलचण्डिके ऐं क्रूं फट् स्वाहेत्येवं चाप्येकविंशाक्षरो मनुः पूज्यः कल्पतरुश्चैव भक्तानां सर्वकामदः दशलक्षजपेनैव मन्त्रसिद्धिर्भवेन्द्रिणां मन्त्रसिद्धिर्भवेद् यस्य स विष्णुः सर्वकामदः ध्यानं च श्रूयतां ब्रह्मन् वेदोक्तं सर्वसम्मतं देवीं षोडशवर्षीयां रम्यां सुस्थिरयौवनां सर्वरूपगुणाढ्यां च कोमलाङ्गीं मनोहरां श्वेतचम्पकवर्णाभां चन्द्रकोटिसमप्रभां वह्निशुद्धांशुकाधानां रत्नभूषणभूषितां बिभ्रतीं कबरीभारं मल्लिकामाल्यभूषितां बिम्बोष्टीं सुदतीं शुद्धां शरत्पद्मनिभाननां ईषद्धास्य प्रसन्नास्यां सुनीलोत्पललोचनां जगद्धात्रीं च दात्रीं च सर्वेभ्यः सर्वसम्पदां संसारसागरे घोरे पीतरूपां वरां भजे। देव्याश्च ध्यानमित्येवं स्तवनं श्रूयतां मुने प्रयतः सङ्कटग्रस्तो येन तुष्टाव शङ्करः। रक्ष रक्ष जगन्मातर देवी मङ्गलचण्डिके संहर्त्री विपदां राशिर् हर्षमङ्गलकारिके हर्षमङ्गलदक्षे च हर्षमङ्गलचण्डिके शुभे मङ्गलदक्षे च शुभमङ्गलचण्डिके मङ्गले मङ्गलार्हे च सर्वमङ्गलमङ्गले शतां मङ्गलदे देवी सर्वेषां मङ्गलालये पूज्या मङ्गलवारे च मङ्गलाभीष्टदैवते पूज्ये मङ्गलभूपस्य मनुवंशस्य सन्ततं मङ्गलाधिष्ठात्रिदेवी मङ्गलानां च मङ्गले संसारमङ्गलाधारे मोक्षमङ्गलदायिनि सारे च मङ्गलाधारे पारे त्वं सर्वकर्मणां प्रतिमङ्गलवारे च पूज्ये त्वं मङ्गलप्रदे स्तोत्रेणानेन शम्भुश्च स्तुत्वा मङ्गलचण्डिकां प्रतिमङ्गलवारे च पूजां कृत्वा गतः शिवः। देव्याश्च मङ्गलस्तोत्रं यः शृणोति समाहितः तन्मङ्गलं भवेच्छस्वन् न भवेत् तद् अमङ्गलं। प्रथमे पूजिता देवी शम्भुना सर्वमङ्गला द्वितीये पूजिता देवी मङ्गलेन ग्रहेण च तृतीये पूजिता भद्रा मङ्गलेन नृपेण च चतुर्थे मङ्गले वारे सुन्दरीभिश्च पूजिता पञ्चमे मङ्गलाकाङ्क्षैर्नरैर्मङ्गलचण्डिका पूजिता प्रतिविश्वेषु विश्वेशैः पूजिता सदा ततः सर्वत्र सम्पूज्य सा बभूव सुरेश्वरी। देवादिभिश्च मुनिभिर्मनुभिर्मानवैर्मुने देव्याश्च मङ्गलस्तोत्रं यः शृणोति समाहितः तन्मङ्गलं भवेच्छस्वन् न भवेत् तद् अमङ्गलं। वर्धन्ते तत्पुत्रपौत्रा मङ्गलं च दिने दिने। अथ श्रीमङ्गलस्तोत्र। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं। स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभागो भगवन् भक्तवत्सल
त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्ताप नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। अथ श्री मंगल कवचा रक्तांबरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः अंगारकः शिरो रक्षेर्मुखं वै धरणीसुतः स्रवौ रक्तांबरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः कटिं मे ग्रहराजश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। अथ श्री हनुमान मंगलाष्टकम्। वैशाखे मासि कृष्णायां दशम्यां मन्दवासरे पूर्वाभाद्रा प्रभूताय मङ्गलं श्रीहनुमते करुणारसपूर्णाय फलापूपप्रियाय च माणिक्यहारकण्ठाय मङ्गलं श्रीहनुमते सुवर्चलाकलत्राय चतुर्भुजधराय च उष्ट्रारूढाय वीराय मङ्गलं श्रीहनुमते दिव्यमङ्गलदेहाय पीताम्बरधराय च तप्तकाञ्चनवर्णाय मङ्गलं श्रीहनुमते भक्तरक्षणशीलाय जानकीशोकहारिणे सृष्टिकारणभूताय मङ्गलं श्रीहनुमते रम्भावनविहाराय गन्धमादनवासिने सर्वलोकैकनाथाय मङ्गलं श्रीहनुमते पञ्चाननाय भीमाय कालनेमिहराय च कौण्डिन्यगोत्रजाताय मङ्गलं श्रीहनुमते केसरीपुत्रदिव्याय सीतान्वेषपराय च वानराणां वरिष्ठाय मङ्गलं श्रीहनुमते। अथ श्री शिवमङ्गलस्तोत्रम्। मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्निलोचनो मम मङ्गलं यन्मङ्गलं कुमारस्य गिरिजाकल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलं मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलं गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलं त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलं ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलं हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलं यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम्। अथ श्री सिद्धकुञ्जिका स्तोत्रम्। शिव उवाच शृणु देवि प्रवक्ष्यामि कुञ्जिका स्तोत्रमुत्तमम्
येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। न कवचं नार्गलास्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनं कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवि देवानामपि दुर्लभं गोपनीयं प्रयत्नेन स्वयोनिरिव पार्वती मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठमात्रेण संसिद्धित् कुञ्जिकास्तोत्रमुत्तमम्। अथ मन्त्रः ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ॐ ग्लौं हूं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डायै विच्चे ज्वल हं सं लं क्षं फट् स्वाहा। नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिनि नमः कैटभहारिण्यै नमस्ते महिषार्दिनि नमस्ते शुम्भहन्त्यै च निशुम्भासुरघातिनि। जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे ऐङ्कारी सृष्टिरूपायै ह्रीङ्कारी प्रतिपालिका क्लीङ्कारी कामरूपिण्यै बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चे चाभयदा नित्यं नमस्ते मन्त्ररूपिणि। धां धीं धूं धूर्जटिः पत्नी वां वीं ऊं वागधीश्वरी क्रां क्रीं क्रूं कुञ्जिका देवी शां शीं शूं मे शुभं कुरु। हुं हुं हुङ्काररूपिण्यै जं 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 जम्भनादिनि ह्रां ह्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमो नमः। अं कं चं टं तं पं यं शं वीं दूं ऐं वीं हं क्षं धिजाग्रं धिजाग्रं त्रोटय त्रोटय दीप्तं कुरु कुरु स्वाहा। पां पीं पूं पार्वती पूर्णा खां खीं खूं खेचरी तथा शां शीं शूं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिः अरण्ये रोदनं यथा। श्रीमङ्गला गौरी श्रीमङ्गलदेव श्रीहनुमद्देव श्रीशाम्ब सदाशिव श्रीजगदम्बार्पणमस्तु। अथ श्रीमङ्गला गौरी स्तोत्र। ॐ ह्रीं श्रीं क्लीं सर्वपूज्ये देवी मङ्गलचण्डिके ऐं क्रूं फट् स्वाहेत्येवं चाप्येकविंशाक्षरो मनुः पूज्यः कल्पतरुश्चैव भक्तानां सर्वकामदः दशलक्षजपेनैव मन्त्रसिद्धिर्भवेन्द्रिणां मन्त्रसिद्धिर्भवेद् यस्य स विष्णुः सर्वकामदः। ध्यानं च श्रूयतां ब्रह्मन् वेदोक्तं सर्वसम्मतं देवीं षोडशवर्षीयां रम्यां सुस्थिरयौवनां सर्वरूपगुणाढ्यां च कोमलाङ्गीं मनोहरां श्वेतचम्पकवर्णाभां चन्द्रकोटिसमप्रभां वह्निशुद्धांशुकाधानां रत्नभूषणभूषितां बिभ्रतीं कबरीभारं मल्लिकामाल्यभूषितां बिम्बोष्टीं सुदतीं शुद्धां शरत्पद्मनिभाननां ईषद्धास्य प्रसन्नास्यां सुनीलोत्पललोचनां जगद्धात्रीं च दात्रीं च सर्वेभ्यः सर्वसम्पदां संसारसागरे घोरे पीतरूपां वरां भजे। देव्याश्च ध्यानमित्येवं स्तवनं श्रूयतां मुने प्रयतः सङ्कटग्रस्तो येन तुष्टाव शङ्करः। रक्ष रक्ष जगन्मातर देवी मङ्गलचण्डिके संहर्त्री विपदां राशिर् हर्षमङ्गलकारिके हर्षमङ्गलदक्षे च हर्षमङ्गलचण्डिके शुभे मङ्गलदक्षे च शुभमङ्गलचण्डिके मङ्गले मङ्गलार्हे च सर्वमङ्गलमङ्गले शतां मङ्गलदे देवी सर्वेषां मङ्गलालये पूज्या मङ्गलवारे च मङ्गलाभीष्टदैवते पूज्ये मङ्गलभूपस्य मनुवंशस्य सन्ततं मङ्गलाधिष्ठात्रिदेवी मङ्गलानां च मङ्गले
संसारमङ्गलाधारे मोक्षमङ्गलदायिनि सारे च मङ्गलाधारे पारे त्वं सर्वकर्मणां प्रतिमङ्गलवारे च पूज्ये त्वं मङ्गलप्रदे स्तोत्रेणानेन शम्भुश्च स्तुत्वा मङ्गलचण्डिकां प्रतिमङ्गलवारे च पूजां कृत्वा गतः शिवः देव्याश्च मङ्गलस्तोत्रं यः शृणोति समाहितः तन्मङ्गलं भवेच्छस्वन् न भवेत् तद् अमङ्गलं प्रथमे पूजिता देवी शम्भुना सर्वमङ्गला द्वितीये पूजिता देवी मङ्गलेन ग्रहेण च तृतीये पूजिता भद्रा मङ्गलेन नृपेण च चतुर्थे मङ्गले वारे सुन्दरीभिश्च पूजिता पञ्चमे मङ्गलाकाङ्क्षैर्नरैर्मङ्गलचण्डिका पूजिता प्रतिविश्वेषु विश्वेशैः पूजिता सदा ततः सर्वत्र सम्पूज्य सा बभूव सुरेश्वरी देवादिभिश्च मुनिभिर्मनुभिर्मानवैर्मुने देव्याश्च मङ्गलस्तोत्रं यः शृणोति समाहितः तन्मङ्गलं भवेच्छस्वन् न भवेत् तद् अमङ्गलं वर्धन्ते तत्पुत्रपौत्रा मङ्गलं च दिने दिने। अथ श्री मङ्गलस्तोत्र। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजापीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। अथ श्री मङ्गलकवच। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः अङ्गारकः शिरो रक्षेन्मुखं वै धरणीसुतः स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः कटिं मे ग्रहराजश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। अथ श्री हनुमान मङ्गलाष्टकम्। वैशाखे मासि कृष्णायां दशम्यां मन्दवासरे पूर्वाभाद्रा प्रभूताय मङ्गलं श्रीहनुमते करुणारसपूर्णाय फलापूपप्रियाय च
माणिक्यहारकण्ठाय मङ्गलं श्रीहनुमते सुवर्चलाकलत्राय चतुर्भुजधराय च उष्ट्रारूढाय वीराय मङ्गलं श्रीहनुमते दिव्यमङ्गलदेहाय पीताम्बरधराय च तप्तकाञ्चनवर्णाय मङ्गलं श्रीहनुमते भक्तरक्षणशीलाय जानकीशोकहारिणे सृष्टिकारणभूताय मङ्गलं श्रीहनुमते रम्भावनविहाराय गन्धमादनवासिने सर्वलोकैकनाथाय मङ्गलं श्रीहनुमते पञ्चाननाय भीमाय कालनेमिहराय च कौण्डिन्यगोत्रजाताय मङ्गलं श्रीहनुमते केसरीपुत्रदिव्याय शीतान्वेषपराय च वानराणां वरिष्ठाय मङ्गलं श्रीहनुमते। अथ श्री शिवमङ्गलस्तोत्रम्। मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्निलोचनो मम मङ्गलं यन्मङ्गलं कुमारस्य गिरिजाकल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलं। मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलं गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलं। त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलं। ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलं। हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलं। यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम्। अथ श्री सिद्धकुञ्जिका स्तोत्रम्। शिव उवाच शृणु देवि प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमं येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। न कवचं नार्गलास्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनं कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवि देवानामपि दुर्लभं गोपनीयं प्रयत्नेन स्वयोनिरिव पार्वती मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठमात्रेण संसिद्धित् कुञ्जिकास्तोत्रमुत्तमम्। अथ मन्त्रः ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ॐ ग्लौं हूं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डायै विच्चे ज्वल हंसं लं क्षं फट् स्वाहा। नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिनि नमः कैटभहारिण्यै नमस्ते महिषार्दिनि नमस्ते शुम्भहन्त्यै च निशुम्भासुरघातिनि। जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे ऐङ्कारी सृष्टिरूपायै ह्रीङ्कारी प्रतिपालिका क्लीङ्कारी कामरूपिण्यै बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चे चाभयदा नित्यं नमस्ते मन्त्ररूपिणि। धां धीं धूं धूर्जटिः पत्नी वां वीं ऊं वागधीश्वरी क्रां क्रीं क्रूं कुञ्जिका देवी शां शीं शूं मे शुभं कुरु। हुं हुं हुङ्काररूपिण्यै जं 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 जम्भनादिनि ह्रां ह्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमो नमः। अं कं चं टं तं पं यं शं वीं दूं ऐं वीं हं क्षं धिजाग्रं धिजाग्रं त्रोटय त्रोटय दीप्तं कुरु कुरु स्वाहा। पां पीं पूं पार्वती पूर्णा खां खीं खूं खेचरी तथा शां शीं शूं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी
हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिः अरण्ये रोदनं यथा। श्रीमङ्गला गौरी श्रीमङ्गलदेव श्रीहनुमद्देव श्रीसाम्ब सदाशिव श्रीजगदम्बार्पणमस्तु। अथ श्रीमङ्गला गौरी स्तोत्र। ॐ ह्रीं श्रीं क्लीं सर्वपूज्ये देवी मङ्गलचण्डिके ऐं क्रूं फट् स्वाहेत्येवं चाप्येकविंशाक्षरो मनुः पूज्यः कल्पतरुश्चैव भक्तानां सर्वकामदः दशलक्षजपेनैव मन्त्रसिद्धिर्भवेन्द्रिणां मन्त्रसिद्धिर्भवेद् यस्य स विष्णुः सर्वकामदः ध्यानं च श्रूयतां ब्रह्मन् वेदोक्तं सर्वसम्मतं देवीं षोडशवर्षीयां रम्यां सुस्थिरयौवनां सर्वरूपगुणाढ्यां च कोमलाङ्गीं मनोहरां श्वेतचम्पकवर्णाभां चन्द्रकोटिसमप्रभां वह्निशुद्धांशुकाधानां रत्नभूषणभूषितां बिभ्रतीं कबरीभारं मल्लिकामाल्यभूषितां बिम्बोष्टीं सुदतीं शुद्धां शरत्पद्मनिभाननां ईषद्धास्य प्रसन्नास्यां सुनीलोत्पललोचनां जगद्धात्रीं च दात्रीं च सर्वेभ्यः सर्वसम्पदां संसारसागरे घोरे पीतरूपां वरां भजे। देव्याश्च ध्यानमित्येवं स्तवनं श्रूयतां मुने प्रयतः सङ्कटग्रस्तो येन तुष्टाव शङ्करः। रक्ष रक्ष जगन्मातर देवी मङ्गलचण्डिके संहर्त्री विपदां राशिर् हर्षमङ्गलकारिके हर्षमङ्गलदक्षे च हर्षमङ्गलचण्डिके शुभे मङ्गलदक्षे च शुभमङ्गलचण्डिके मङ्गले मङ्गलार्हे च सर्वमङ्गलमङ्गले शतां मङ्गलदे देवी सर्वेषां मङ्गलालये पूज्या मङ्गलवारे च मङ्गलाभीष्टदैवते पूज्ये मङ्गलभूपस्य मनुवंशस्य सन्ततं मङ्गलाधिष्ठात्रिदेवी मङ्गलानां च मङ्गले संसारमङ्गलाधारे मोक्षमङ्गलदायिनि सारे च मङ्गलाधारे पारे त्वं सर्वकर्मणां प्रतिमङ्गलवारे च पूज्ये त्वं मङ्गलप्रदे स्तोत्रेणानेन शम्भुश्च स्तुत्वा मङ्गलचण्डिकां प्रतिमङ्गलवारे च पूजां कृत्वा गतः शिवः। देव्याश्च मङ्गलस्तोत्रं यः शृणोति समाहितः तन्मङ्गलं भवेच्छस्वन् न भवेत् तद् अमङ्गलं। प्रथमे पूजिता देवी शम्भुना सर्वमङ्गला द्वितीये पूजिता देवी मङ्गलेन ग्रहेण च तृतीये पूजिता भद्रा मङ्गलेन नृपेण च चतुर्थे मङ्गले वारे सुन्दरीभिश्च पूजिता पञ्चमे मङ्गलाकाङ्क्षैर्नरैर्मङ्गलचण्डिका पूजिता प्रतिविश्वेषु विश्वेशैः पूजिता सदा ततः सर्वत्र सम्पूज्य सा बभूव सुरेश्वरी। देवादिभिश्च मुनिभिर्मनुभिर्मानवैर्मुने देव्याश्च मङ्गलस्तोत्रं यः शृणोति समाहितः तन्मङ्गलं भवेच्छस्वन् न भवेत् तद् अमङ्गलं। वर्धन्ते तत्पुत्रपौत्रा मङ्गलं च दिने दिने। अथ श्रीमङ्गलस्तोत्र। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा
स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्ताप नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। अथ श्री मंगल कवचम् रक्तांबरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः अंगारकः शिरो रक्षेन्मुखं वै धरणीसुतः स्रवौ रक्तांबरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः कटिं मे ग्रहराजश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। अथ श्री हनुमान मंगलाष्टकम् वैशाखे मासि कृष्णायां दशम्यां मन्दवासरे पूर्वाभाद्रा प्रभूताय मंगलं श्री हनुमते करुणारसपूर्णाय फलापूपप्रियाय च माणिक्यहारकण्ठाय मंगलं श्री हनुमते सुवर्चलाकलत्राय चतुर्भुजधराय च उष्ट्रारूढाय वीराय मंगलं श्री हनुमते दिव्यमंगलदेहाय पीताम्बरधराय च तप्तकाञ्चनवर्णाय मंगलं श्री हनुमते भक्तरक्षणशीलाय जानकीशोकहारिणे सृष्टिकारणभूताय मंगलं श्री हनुमते रम्भावनविहाराय गन्धमादनवासिने सर्वलोकैकनाथाय मंगलं श्री हनुमते पंचाननाय भीमाय कालनेमिहराय च कौण्डिन्यगोत्रजाताय मंगलं श्री हनुमते केसरीपुत्रदिव्याय सीतान्वेषपराय च वानराणां वरिष्ठाय मंगलं श्री हनुमते। अथ श्री शिवमंगल स्तोत्रम् मंगलं भगवान् शम्भुर्मंगलं पुरुषासनः मंगलं सोमसूर्याग्नि लोचनो मम मंगलं यन्मंगलं कुमारस्य गिरिजाकल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मंगलं मंगलं पार्वतीनाथो मंगलं जाह्नवीधरः मंगलं गिरिजादेवी मंगलं सर्वमंगलं गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मंगलं त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मंगलं ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मंगलं कार्यं तन्मे भवतु मंगलं हारभूषणकेयूर लीलाभुजगभूषयोः शिवयोः सदृशोद्वाहे तन्मे भवतु मंगलं यः शिवो नाम रूपाभ्यां या देवी सर्वमंगला तयोः संसरणात् पुंसां सर्वतो जयमंगलम्। अथ श्री सिद्धकुंजिका स्तोत्रम्
शिव उवाच शृणु देवि प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमं येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। न कवचं नार्गलास्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनं कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवि देवानामपि दुर्लभं गोपनीयं प्रयत्नेन स्वयोनिरिव पार्वती मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठमात्रेण संसिद्धित् कुञ्जिकास्तोत्रमुत्तमम्। अथ मन्त्रः ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ॐ ग्लौं हूं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डायै विच्चे ज्वल हं सं लं क्षं फट् स्वाहा। नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिनि नमः कैटभहारिण्यै नमस्ते महिषार्दिनि नमस्ते शुम्भहन्त्यै च निशुम्भासुरघातिनि। जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे ऐङ्कारी सृष्टिरूपायै ह्रीङ्कारी प्रतिपालिका क्लीङ्कारी कामरूपिण्यै बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चे चाभयदा नित्यं नमस्ते मन्त्ररूपिणि। धां धीं धूं धूर्जटिः पत्नी वां वीं ऊं वागधीश्वरी क्रां क्रीं क्रूं कुञ्जिका देवी शां शीं शूं मे शुभं कुरु। हुं हुं हुङ्काररूपिण्यै जं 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 जम्भनादिनि ह्रां ह्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमो नमः। अं कं चं टं तं पं यं शं वीं दूं ऐं वीं हं क्षं धिजाग्रं धिजाग्रं त्रोटय त्रोटय दीप्तं कुरु कुरु स्वाहा। पां पीं पूं पार्वती पूर्णा खां खीं खूं खेचरी तथा शां शीं शूं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिः अरण्ये रोदनं यथा। श्रीमङ्गला गौरी श्रीमङ्गलदेव श्रीहनुमद्देव श्रीशाम्ब सदाशिव श्रीजगदम्बार्पणमस्तु।